पद्यन्ते प्रतिष्ठा वै वै प्रतिष्ठा पद्यन्ते पद्यन्ते प्रतिष्ठा वै वै प्रतिष्ठा प्रतिष्ठा वा एकविपुंस एकविपुंसो वै प्रतिष्ठा प्रतिष्ठा वा एकविपुंसः प्रतिष्ठा एकविपुंस एकविपुंसो वै वा एकविपुंस प्रतिष्ठा प्रतिष्ठैकविपुंसो वै वा एकविपुंस प्रतिष्ठा एकविपुंस प्रतिष्ठा प्रतिष्ठैकविपुंस एकविपुंस प्रतिष्ठा गार्हपत्यो गार्हपत्यः प्रतिष्ठैकविपुंस एकविपुंस प्रतिष्ठा गार्हपत्यः एकविपुंस इत्येकविपुंसः गार्हपत्यो गार्हपत्यः प्रतिष्ठा प्रतिष्ठा गार्हपत्य एकविपुंसस्यैकविपुंसस्य गार्हपत्यः प्रतिष्ठा प्रतिष्ठा गार्हपत्य एकविपुंसस्य प्रतिष्ठा गार्हपत्य एकविपुंसस्यैकविपुंसस्य गार्हपत्यो गार्हपत्य एकविपुंसस्यैवैवैकविपुंसस्य गार्हपत्यो गार्हपत्य एकविपुंसस्यैव गार्हपत्य इति गार्हपत्यः एकविपुंसस्यैवैवैकविपुंसस्यैकविपुंसस्यैव प्रतिष्ठां प्रतिष्ठामेवैकविपुंसस्यैकविपुंसस्यैव प्रतिष्ठाम् एकविपुंसस्येत्येकविपुंसस्य एव प्रतिष्ठां प्रतिष्ठामेवैव प्रतिष्ठां गार्हपत्यं गार्हपत्यं प्रतिष्ठामेवैव प्रतिष्ठां गार्हपत्यं प्रतिष्ठां गार्हपत्यं गार्हपत्यं प्रतिष्ठां प्रतिष्ठां गार्हपत्यमन्वनु गार्हपत्यं प्रतिष्ठां प्रतिष्ठां गार्हपत्यमनो प्रतिष्ठामिति प्रतिष्ठा गार्हपत्यमन्वनु गार्हपत्यं गार्हपत्यमनु प्रतिप्रत्यनु गार्हपत्यं गार्हपत्यमनु प्रति गार्हपत्यमिति गार्हपत्यं मनु प्रतिप्रत्यं मनु प्रतिष्ठते प्रतिप्रत्यं मनु प्रतिष्ठते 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 प्रत्यग्निमग्निं प्रतिष्ठते प्रत्यग्निं प्रत्यग्निमग्निं प्रतिप्रत्यग्निज्ञानस्तिज्ञानो अग्निं प्रतिप्रत्यग्निज्ञानः अग्निज्ञानस्तिज्ञानो अग्निमग्निज्ञानस्तिष्ठते ज्ञानो अग्निमग्निज्ञानस्तिष्ठते ज्ञानस्तिष्ठते ज्ञानस्तिज्ञानस्तिष्ठते यो यस्तिष्ठते ज्ञानस्तिज्ञानस्तिष्ठते यः यो यस्तिष्ठते य एवमेव यस्तिष्ठते य एवं य एवमेव यो य एवं वेद वेदैवयो य एवं वेद वेदैवमेवं वेद पञ्चशतीकं पञ्चशतीकं वेदैवमेवं वेद पञ्चशतीकं वेद पञ्चशतीकं पञ्चशतीकं वेद वेद पञ्चशतीकं चिन्वेद चिन्वेद पञ्चशतीकं वेद वेद पञ्चशतीकं चिन्वेद पञ्चशतीकं चिन्वेद चिन्वेद पञ्चशतीकं पञ्चशतीकं चिन्वेद प्रथमं प्रथमं चिन्वेद पञ्चशतीकं पञ्चशतीकं चिन्वेद प्रथमं पञ्चशतीकमिति पञ्चशतीकं चिन्वेद प्रथमं प्रथमं चिन्वेद चिन्वेद प्रथमं चिन्वाणश्चिन्वाणः प्रथमं चिन्वेद चिन्वेद प्रथमं चिन्वाणः चिन्वाणः प्रथमं प्रथमं चिन्वाणः पान्तः पान्तश्चिन्वाणः प्रथमं प्रथमं चिन्वाणः पान्तः चिन्वाणः पान्तः पान्तश्चिन्वाणश्चिन्वाणः पान्तो यज्ञो यज्ञः पान्तश्चिन्वाणश्चिन्वाणः पान्तो यज्ञः पान्तो यज्ञो यज्ञः पान्तः पान्तो यज्ञः पान्तः पान्ता यज्ञः पान्तः पान्तो यज्ञः पान्ताः यज्ञः पान्ताः पान्ता यज्ञो यज्ञः पान्ताः पशवः पशवः पान्ता यज्ञो यज्ञः पान्ताः पशवः पान्ताः पशवः पशवः पान्ताः पान्ताः पशवो यज्ञे यज्ञं पशवः पान्ताः पान्ताः पशवो यज्ञं पशवो यज्ञे यज्ञं पशवः पशवो यज्ञमेवैव यज्ञं पशवः पशवो यज्ञमेव यज्ञमेवैव यज्ञे यज्ञमेव पशोन् पशोनेव यज्ञे यज्ञमेव पशोन् एव पशोन् पशोनेवैव पशोनवाव पशोनेवैव पशोनवाव पशोन् पशोनवरुन्धे रुन्धेव पशोन् पशोनवरुन्धे वरुन्धे रुन्धे वावरुन्धे तुषिदीकं तुषिदीकमुं रुन्धे वावरुन्धे तुषिदीकं रुन्धे तुषिदीकं तुषिदीकमुं रुन्धे रुन्धे तुषिदीकं चिन्वेद चिन्वेद तुषिदीकमुं रुन्धे रुन्धे तुषिदीकं चिन्वेद तुषिदीकं चिन्वेद चिन्वेद तुषिदीकं तुषिदीकं चिन्वेद द्वितीयं द्वितीयं चिन्वेद तुषिदीकं तुषिदीकं चिन्वेद द्वितीयं तुषिदीकं चिन्वेद द्वितीयं द्वितीयं चिन्वेद चिन्वेद द्वितीयं चिन्वाणश्चिन्वाणो द्वितीयं चिन्वेद चिन्वेद द्वितीयं चिन्वाणः द्वितीयं चिन्वाणश्चिन्वाणो द्वितीयं द्वितीयं चिन्वाणस्त्रयस्त्रयश्चिन्वाणो द्वितीयं द्वितीयं चिन्वाणस्त्रयः चिन्वाणस्त्रयस्त्रयश्चिन्वाणश्चिन्वाणस्त्रय इमे इमे त्रयश्चिन्वाणश्चिन्वाणस्त्रय इमे इमे त्रयस्त्रय इमे लोका लोका इमे त्रयस्त्रय इमे लोका इमे लोका लोका इमे इमे लोका
प्रतिलोकेषु लोकेषु प्रतिष्ठति प्रतिष्ठत्येकसिद्धीकमेकसिद्धीकं तिष्ठति प्रतिष्ठत्येकसिद्धीकं तिष्ठत्येकसिद्धीकमेकसिद्धीकं तिष्ठति तिष्ठत्येकसिद्धीकं चिन्वीतैकसिद्धीकं तिष्ठति तिष्ठत्येकसिद्धीकं चिन्वीत एकसिद्धीकं चिन्वीत चिन्वीतैकसिद्धीकमेकसिद्धीकं चिन्वीत तृतीयं तृतीयं चिन्वीतैकसिद्धीकमेकसिद्धीकं चिन्वीत तृतीयम् एकसिद्धीकमित्येकसिद्धीकं चिन्वीत तृतीयं तृतीयं चिन्वीत चिन्वीत तृतीयं चिन्वानस्तृतीयं चिन्वीत चिन्वीत तृतीयं चिन्वानः तृतीयं चिन्वानस्तृतीयं तृतीयं चिन्वानः एकदैकधा चिन्वानस्तृतीयं तृतीयं चिन्वानः एकधा एकधा चिन्वानश्चिन्वानः एकधा वै वा एकधा चिन्वानश्चिन्वानः एकधा वै वा एकधैकधा वै सुवर्गः सुवर्गो वा एकधैकधा वै सुवर्गः एकधेत्येकधा वै सुवर्गः सुवर्गो वै सुवर्गो लोको लोकः सुवर्गो वै सुवर्गो लोकः स्वर्गो लोको लोकः सुवर्गः सुवर्गो लोक एकवृथा लोकः सुवर्गः सुवर्गो लोक एकवृथा स्वर्ग इति सुवः
अन्नाद्ये प्रति प्रत्यन्नाद्येन्नाद्ये